शतेषु जायते शूरः। उद्याने प्रभूता जनसंख्या आसीत्। सर्वे जनाः व्यायाममग्नाः। अत्र आगत्य अहमपि सोत्साहं प्रभातचलनम् आरब्धवान्। मया सह मम 2 वयस्यौ अपि आस्ताम्। कलाकोत्तरम् अस्माकं प्रभातचलनं समाप्तं। तदनन्तरं हरिततृणे कटं प्रसार्य वयं वज्रासने उपविष्टवन्तः। किञ्चित् कालपर्यन्तम् अनुलोमविलोम नाम प्राणायामं कृतवन्तः। प्राणवायुना अखिलं शरीरं सम्पृक्तम्। उषःकाले प्राणायामेन नवोत्साहः उत्पन्नः। किञ्चित् कालादनन्तरं जनसंख्या न्यूनीभूता। वयमपि प्रस्थितवन्तः। हा, रम्यकालः खलु। अस्माकं दिनचर्या सत्यमेव शोभना। कियत् प्रफुल्लितं वातावरणं। मम एकः वयस्यः उक्तवान्। आम्, व्यायामेन प्राणायामेन जीवनकालः वर्धते। सर्वे मस्तिष्कशूलाः अचिरात् एव शून्यीभवन्ति इति अपरः वयस्यः उक्तवान्। अस्तु भोः, इदानीं गृहं गच्छामः। रे, तिष्ठ मुहूर्तम्। अद्य रविवासरः। तत्र पश्य, एकः विक्रेता अस्ति। किञ्चित् खारीसेङ् क्रीणामः इति उक्त्वा अहं खारीसेङ् क्रीतवान्। 2 मध्ये एकाय दत्तवान्। तृतीयः तु तूष्णीम् अखादित्वा मार्गक्रमणं कृतवान्। वार्तालापः तु प्रचलितः एव। प्राप्ते गृहसङ्कुले सति वार्तालापः समाप्तः। अहमपि गृहम् आगतवान्। रविवासरः आसीत्, अतः अद्य दिनक्रमः शिथिलः जातः। अहं प्रथमं वृत्तपत्रं पठितवान्। पुनरेकवारं कषायपेयपानं भूतं। स्नानाय विरामं दत्तवान्। दूरचित्रवाण्यां चित्रपटं दृष्टवान्। तदनन्तरं तु पूज्यमातुः कोपाविष्टे नेत्रे प्रपश्य स्नानं कृतवान् एव। स्नानोत्तरं रविवासरविशिष्टं भोजनम् इच्छितवान्। अयि द्वितीये, भोजनं सिद्धं किल? किञ्चित् विरमतु भोः, पत्नी अस्मि, न तु यन्त्रनारी, सा उक्तवती। तस्याः इदम् उत्तरम् अधुना कण्ठस्थीभूतम्। प्रभातकालः अनेन संवादेन एव प्रारभते। अस्तु, अचिरात् एव सा मां तथा श्वश्रूम् अन्नं परिवेशितवती। भोजनम् उत्तमं भूतम्। भोजनोत्तरं प्रधानकक्षे आगत्य अहं दोलासन्दे उपविष्टवान्। किञ्चित् पुगचूर्णं खादितुं पेटिकां गृहीतवान्। पेटिकायां सम्पूर्णः पुगगोलः आसीत्। पुगकर्तकः तु मलिनः जातः। अधुना किं कुर्यात्? किञ्चित् विचिन्त्य अहं तं पुगगोलकं लघुग्राव्णा भेदितवान्। एकं लघुखण्डं खादितवान्। चिरकालोत्तरं कृतः पराक्रमः यशस्वीभूतः। परन्तु शनैः शनैः अहं दन्ते पीडाम् अनुभूतवान्। दन्तावेष्टनात् रक्तं प्रवाहितम्। इदानीं तु दन्तपीडा असह्या जाता। मम आक्रोशम् आकर्ण्य श्वश्रूस्नुषे तत्र आगतवत्यौ। वक्तुम् असमर्थः अहं सचिह्नं सूचितवान् यत् मम दन्ते पीडा अस्ति, किमपि करोतु। मातोश्री सत्वरं कार्पासकर्पूरौ आनीय पीडितदन्ते स्थापितवती। श्यः, किमर्थं पराक्रमः कृतः मया? किञ्चित् कालादनन्तरं मम अनुजः सचिनः आगतवान्। तेन चित्रपटस्य चिटिकाः आनीताः, किन्तु अधुना ताः मत्कृते अवकरतुल्याः आसन्। मम भार्या तस्याः देवरं सर्वं साद्यन्तम् अकीर्तयत्। बन्धो, आवां दन्तवैद्यालये गच्छावः। कार्पासकर्पूरौ पीडाशमनाय असमर्थौ। हरे राम, अधुना शरीरपीडया सह धनपीडा अपि उत्पन्ना। अहं तु बाल्यात् प्रभृति दन्तवैद्यात् बिभामि। अतः दन्तवैद्यालयं गन्तुम् अहं विरुद्धवान्। अखिलः माध्याह्नः अस्मिन्नेव काण्डे असरत्। सायङ्काले पिताश्री प्रत्यागतवान्। सः बहुकालात् अनन्तरं मम अग्रजायाः गृहं गत्वा आनन्दितः। किन्तु मम पराक्रमम् आकर्ण्य सः मह्यम् अकुप्यत्। शनैः शनैः सायङ्कालः अपि असरत्।
रात्रौ मत्कृते सर्वे कुटुम्बिनः जागृताः आसन्। प्रातःकाले पीडाशामक औषधात् अहं निद्रिस्तवान्, किन्तु यदा जागृतवान् तदा पुनश्च दन्तपीडाम् अनुभूतवान्। प्रभाते मम विरोधं दुर्लक्ष्य पिताश्री स्वस्य परिचितं वैद्यं सम्पर्कं कृतवान्। आवां वैद्यालयं गन्तुं सिद्धीभूतौ। तदा एव पितुः कार्यालयिनौ सुहृदौ आगतवन्तौ। ताभ्यां सह सम्भाषणम् आरब्धम्। किञ्चित् सम्भाषणं तथा कषायपेयपानं भूत्वा पिताश्री अवदत्, क्षम्यतां, सम्प्रति व्यस्तः अस्मि, पुनर्मिलामः। तदनन्तरं तु आवां प्रस्थितवन्तौ। दन्तवैद्यालये नैके रुग्णाः मलिनमुखैः उपविष्टवन्तः। तान् दृष्ट्वा मम भयं वृद्धिं गतम्। कलाकोत्तरं स्वागतकारः माम् आहूतवान्। मम पादौ कम्पितौ, कण्ठः शुष्कः जातः, किन्तु तातः अक्षणात् कोपं दर्शयित्वा बलेन प्रेषितवान्। अहम् अन्ते आगतवान्। तत्र शान्तता आसीत्। वैद्यमहोदयः प्रतीक्षां कृतवान्। सः माम् आसन्दे उपविष्टुम् आदिशत्। माम् अपृच्छत्, किम् अभवत्? मम महोदय, अहं दन्तेन पुगखण्डं भेदितवान्, किन्तु भवान् केवलं पीडाशामकं भेषजं ददातु, शस्त्रप्रयोगं मा करोतु। अत्र दन्तवैद्यः कः अस्ति? अहम् उत भवान्? न हि भवान् एव अस्ति। अहं तु प्रथमम् आगतवान् अत्र, अतः तर्हि तूष्णीम् उपविशतु इति उक्त्वा सः स्वस्य मुखे मुखवस्त्रं धारयितवान्। मम मुखं प्रसार्य एकं शस्त्रं मुखे स्थापितवान्। 10-15 निमिषानि ग्लानिपूर्णानि। किं कृतं तेन? उत्तिष्ठतु, सः अवदत्। अहं शनैः शनैः इहलोके प्रत्यागतवान्। तस्याम् उत्पीठिकायाम् एकस्मिन् काचपात्रे एकः धवलः दन्तः आसीत्। तेन मुखे कृत्रिमदन्तः आरोपितः। अहं धन्यवादान् वक्तुं यत्नवान्, किन्तु किमपि न उक्त्वा दन्तसुरक्षापत्रिका, शुल्कपत्रिका, भेषजपत्रिका एताः पत्रिकाः सः मह्यं दत्तवान्। स्वागतकक्षे शुल्कं दत्त्वा तथा औषधानि गृहीत्वा आवां गृहं प्रस्थितवन्तौ। सत्यमस्ति भोः, वृथा भयं शूरस्य शक्तिम् अपि न्यूनीकरोति। एतादृशः शूरः अपि कदाचित् एव जनिं लभते, शतेषु एव जायते।